तारे तारा धीना था से
विद्यार्थी लभते विद्यां विद्यां तर्क व्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। यमिदं पठति स्तोत्रं शुभं तस्य न संशयः। त्राहि मां शरणं।
त्राहि मां शरणागतम्।
Thank you.
जटाजूट समायो ते लोल जिभांतकारिणी द्रुत बुद्धि करे देवी त्राहि मां शरणागतम्
लभते विद्यां विद्यां तर्क व्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। यमिदं पठति स्तोत्रं शुभं तस्य न संशयः। क्रोध धरे रूपे
अष्टभ्यां च चतुर्दश्यां नवम्यां यः पठे नरः षण्मासैः सिद्धिमाप्नोति नात्र इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते Thank you.
यम् इदं पठति स्तोत्रम्
जूट समायुक्ते लोल जिभांतकारिणी द्रुत बुद्धि करे देवी त्राहि मां शरणागतम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। जाड्ये दाने
तारे तारा धीना था
विद्यार्थी लभते विद्यां विद्यां तर्क व्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते।
विद्यार्थी लभते विद्यां विद्यां तर्क व्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। यमिदं पठति स्तोत्रं शुभं तस्य न संशयः। क्रोध धरे रूपे
शरणागतम्। क्रोधधरी रूपे चंड रूपे नमोस्तुते।
सुरासुर
जूट समायुक्ते लोल जिभांतकारिणी द्रुत बुद्धि करे देवी त्राहि मां शरणागतम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। जाड्ये दाने
तारे तारा धीना था
Thank you.
नमस्तुते
चतुर्दश्यां नवम्यां यः पठे नरः षण्मासे सिद्धिमाप्नोति नात्र इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते क्रोध धरे रूपे
विद्यार्थी लभते विद्यां विद्यां तर्क व्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। यमिदं पठति स्तोत्रं शुभं तस्य न संशयः। क्रोध धर
भारतम्। यम इदं पठति स्तोत्रम्।
समायुक्ते लोलजिभान्तकारिणी द्रुतबुद्धि करे देवी त्राहि मां शरणागतम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। जाड्ये दाने तथा
पदं पठति स्तोत्रं शुभं तस्य न संशयः देहि मे मूढत्वं च हरे देहि।
Thank you.
नवम्यः पठे नरः षण्मासे सिद्धिमाप्नोति नात्र कार्याविचारणा। मोक्षार्थी लभते धनार्थी लभते धनम्, विद्यार्थी लभते विद्यां विद्यां तर्क व्याकरणादिकम्, इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। यमिदं पठति स्तोत्रं शुभं तस्य न संशयः।
स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। यमिदं पठति स्तोत्रं शुभं तस्य न संशयः। क्रोध धरे रूपे
Listening to Mahakatha Meditation Mantras, the world's most loved source for healing meditation mantras for peace, positive energy, and abundance.